शोभितं तद्वनं दिव्यं मत्तकोकिलनादितं शोभितं तद्वनं दिव्यं मत्तकोकिलनादितं वसन्तलक्ष्मीसंयुक्तं कामिकामप्रवर्धनं वसन्तलक्ष्मीसंयुक्तं कामिकामप्रवर्धनं शोभितं तद्वनं दिव्यं मत्तकोकिलनादितं वसन्तलक्ष्मीसंयुक्तं कामिकामप्रवर्धनं ताम्रसालादुत्तरत्र सीससालः प्रकीर्तितः ताम्रसालादुत्तरत्र सीससालः प्रकीर्तितः समुच्छ्राय स्मृतोऽप्यस्य सप्तयोजनसङ्ख्यया समुच्छ्राय स्मृतोऽप्यस्य सप्तयोजनसङ्ख्यया ताम्रसालादुत्तरत्र सीससालः प्रकीर्तितः समुच्छ्राय स्मृतोऽप्यस्य सप्तयोजनसङ्ख्यया सन्तानवाटिकामध्ये सालयोस्तु द्वयोर्नृप सन्तानवाटिकामध्ये सालयोस्तु द्वयोर्नृप दशयोजनगन्धस्तु प्रसूनानां समन्ततः दशयोजनगन्धस्तु प्रसूनानां समन्ततः सन्तानवाटिकामध्ये सालयोस्तु द्वयोर्नृप दशयोजनगन्धस्तु प्रसूनानां समन्ततः हिरण्याभानि कुसुमानि उत्फुल्लानि निरन्तरं हिरण्याभानि कुसुमानि उत्फुल्लानि निरन्तरम् अमृतद्रवसंयुक्त फलानि मधुराणि च अमृतद्रवसंयुक्त फलानि मधुराणि च हिरण्याभानि कुसुमानि उत्फुल्लानि निरन्तरम् अमृतद्रवसंयुक्त फलानि मधुराणि च ग्रीष्मऋतुर्नायकस्तस्याः वाटिकाया नृपोत्तमः ग्रीष्मऋतुर्नायकस्तस्याः वाटिकाया नृपोत्तमा सुखश्रीश्च शुचिश्रीश्च द्वे भार्ये जनसम्मते सुखश्रीश्च शुचिश्रीश्च द्वे भार्ये जनसम्मते ग्रीष्मऋतुर्नायकस्तस्याः वाटिकाया नृपोत्तमा सुखश्रीश्च शुचिश्रीश्च द्वे भार्ये जनसम्मते।